केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। अद्य अपह्नुति अलङ्कारं पश्यामः। उपमानोपमेयभावघटितेषु अलङ्कारेषु अपह्नुत्यलङ्कारः अन्यतमः। तस्य लक्षणं भवति प्रकृतं प्रतिषिध्यान्यत् स्थापनं प्रकृतं प्रतिषिध्य अन्यस्थापनं स्याद् अपह्नुतिः इति। प्रकृतं नाम उपमेयं, प्रतिषिध्य निषिध्य इत्यर्थः। शब्दतः अर्थतः वा असत्यं कृत्वा अन्यस्थापनम्, अन्यस्य उपमानस्य स्थापनं, सत्यतया स्थापनम् अपह्नुतिः नाम अलङ्कारः भवति। प्रतिषिध्य इत्यत्र त्वाप्रत्ययस्य पूर्वकालिकत्वम् अत्र न विवक्षितम्। अतः पूर्वं पश्चाद्वा उपमेयस्वरूपप्रतिषेधसहितम् उपमेयस्य उपमानतादात्म्यप्रतीतिः अपह्नुतिः इति लक्षणं फलति। लक्षणे अन्यस्थापनम् इति दलं न भवति चेत् प्रकृतप्रतिषेधे अपह्नुतिः इति भवति। तदा आक्षेपालङ्कारोऽपि प्रकृतप्रतिषेधः समानः, आक्षेपालङ्कारेऽपि तद्भवति इति। अतः अपह्नुतिलक्षणम् अतिव्याप्तं भवेत्। तस्मात् कारणात् अन्यस्थापनम् इत्युक्तम्। आक्षेपे तु अन्यस्थापनं नास्ति इति अतिव्याप्तिर्नास्ति। अपह्नुत्यलङ्कारः द्विविधः। क्वचिद् अपह्नुतिपूर्वकारोपः, क्वचिद् आरोपपूर्वक अपह्नुतिः अपह्नवः इति। क्वचिद् अपह्नवपूर्वकः आरोपः उपमेयस्य प्रतिषेधः प्रथमं भवति। अनन्तरम् उपमानस्य आरोपः अत्र भवति। नेदं नभोमण्डलमम्बुराशिः नैताश्च तारा नवफेनभङ्गाः नायं शशि कुण्डलितः फणीन्द्रो नासौ कलङ्कः शयितो मुरारिः इत्यस्मिन् पद्ये आकाशे पूर्णचन्द्रं दृष्ट्वा कस्यचित् जनस्य इयमुक्तिः। इदम् उपरि विलोक्यमानं नभोमण्डलम्, आकाशमण्डलं न, किन्तु अम्बुराशिः, क्षीरसमुद्रः एव। एताः ताराः नाम नक्षत्राणि न, अपि तु नवफेनभङ्गाः, नूतनसमुद्रफेनखण्डाः एव। अयं पदार्थः शशी नाम चन्द्रः न, अपि तु कुण्डलितः नाम कुण्डलाकारेण कृतशरीरः फणीन्द्रः एव। असौ कलङ्कः, मृगचिह्नं न, किन्तु शयितः, शयनं कुर्वाणः मुरारिः नाम भगवान् विष्णुः। अत्र विशालस्य अतिस्वच्छस्य नभोमण्डलस्य प्रतिषेधपूर्वकं तत्र अम्बुराशेः आरोपः, शुभ्राणां ताराणां प्रतिषेधपूर्वकं नवफेनभङ्गानाम् आरोपः, गोलाकृतेः शशिनः निषेधपूर्वकं फणीन्द्रस्य आरोपः, चन्द्रगतस्य श्यामवर्णस्य कलङ्कस्य प्रतिषेधपूर्वकं मुरारेः आरोपश्च वर्णितः। अत्र अपह्नवपूर्वकम् आरोपात् अपह्नुत्यलङ्कारस्य प्रथमो भेदः भवति। क्वचिद् आरोपपूर्वकः अपह्नवः उपमानस्थापनपूर्वकम् उपमेयस्य प्रतिषेधः वर्ण्यते चेत् अयं प्रकारः। आरोपपूर्वक अपह्नवः इत्युक्ते आदौ उपमानम् उच्यते, पश्चात् उपमेयस्य प्रतिषेधः क्रियते इत्यर्थः। यथा एतद्विभाति चरमाचलचूडचुम्बी हिण्डीरपिण्डरुचिशीतमरीचिबिम्बम् उज्ज्वालितस्य रजनीं मदनानलस्य धूमं दधत् प्रकटलाञ्छनकैतवेन। चरमाचलचूडचुम्बी हिण्डीरपिण्डरुचिशीतमरीचिबिम्बं प्रकटलाञ्छनकैतवेन रजनीम् उज्ज्वालितस्य मदनानलस्य धूमं दधत् विभाति इति अस्य अन्वयः। चरमाचलचूडचुम्बी अस्ताचलस्य शिखरस्य चुम्बनशीलं, हिण्डीरपिण्डरुचिशीतमरीचिबिम्बं फेनसमूहस्य कान्तियुक्तस्य चन्द्रस्य मण्डलं प्रकटलाञ्छनकैतवेन प्रकटितचिह्नस्य व्याजेन रजनीं रात्रिं व्याप्य उज्ज्वालितस्य निर्वापितस्य मदनानलस्य कामाग्नेः धूमं दधत् विभाति प्रकाशते इति अन्वयार्थः। अस्ताचलं गतः चन्द्रः रात्रिं व्याप्य निर्वापितकामाग्नेः धूमं धरन् प्रकाशते इत्यर्थः। अत्र धूमः उपमानं,
लाञ्छनम् उपमेयम्। प्रथमं धूमरूप उपमानम् उपमेये लाञ्छने आरोप्यते, पश्चात् लाञ्छनरूप उपमेयस्य अपघ्नमः क्रियते, अतः आरोपपूर्वकः अपघ्नमः इति अपघ्नुतेः द्वितीयः प्रकारः सम्भवति। अपघ्नुतेः अन्यः प्रकारः अर्थतः अपि प्रकृतस्य प्रतिषेधे सति सम्भवति। विराजति व्योमवपुः पयोधिस्तारामयः तत्र च फेनभङ्गाः। फणीश्वरोऽयं द्विजराजमूर्तिः नवाम्बुदश्रीः न तु तस्य लक्ष्मा। व्योमवपुः पयोधिः आकाशशरीरात्मकः क्षीरसमुद्रः विराजति नाम प्रकाशते। तत्र पयोधौ तारामयाः फेनखण्डाः उपलभ्यन्ते इत्यर्थः। अत्र व्योमतारयोः उपमेययोः प्रतिषेधः वक्तुः अभिप्रायात् पयोधिफेनभङ्गयोः उपमानयोः स्थापनाच्च अपघ्नुत्यलङ्कारः भवति। अत्र नञः शब्दतः उपादानं विना उपमेयप्रतिषेधः इति अर्थतः प्रकृतस्य प्रतिषेधः वर्तते। प्रकारान्तरेणापि अस्य भेदः भवति। एतावता उपमेयनिषेधः उपमानस्थापनञ्च भवति चेत् अपघ्नुत्यलङ्कारः भवति इति ज्ञातम्। इदानीम् उपमानोपमेयोः निषेधस्थापनाभावेपि अपघ्नुत्यलङ्कारः भवति इत्येतत् पश्यामः। गोपनीयं कमप्यर्थं द्योतयित्वा कथञ्चन यदि श्लेषेणान्यथा वान्यथयेत् साप्यपघ्नुतिः। गोपनीयं कमप्यर्थं कथञ्चन द्योतयित्वा यदि श्लेषेण अन्यथा वा अन्यथयेत् सापि अपघ्नुतिः इत्यन्वयः। गोपनीयं लज्जादिकारणात् प्रकाशयितुम् अशक्यं कमप्यर्थं कमपि प्रयोजनं कथञ्चन नाम प्रकारान्तरेण व्यञ्जनया द्योतयित्वा प्रकाश्य यदि श्लेषेण अन्यथा वा प्रकारान्तरेण वा अन्यथयेत् अभिप्रायान्तरेण सङ्गमयेत् सापि अपघ्नुतिः इत्यर्थः। अप्रकाशनीयार्थः प्रकाशितः सन् श्लेषेण प्रकारान्तरेण वा अन्यथा उपपाद्यते चेत् अपघ्नुतेः एषः तृतीयः प्रकारः सम्भवति। अस्मिन् तृतीये प्रकारेपि अस्मिन् श्लेषेण अश्लेषेण इति द्वैविध्यं। तत्र श्लेषेण अपघ्नुतिः एवमस्ति। काले वारिधराणाम् अपतितया नैव शक्यते स्थातुम्। उत्कण्ठितासि तरले नहि सखी पिच्छिलपन्थाः। वर्षाकाले सख्या सह मार्गे गच्छन्ती विरहिणी एवं वदति। वारिधराणां काले वर्षाकाले अपतितया पतिशून्यतया स्थातुम् अवस्थातुं नैव शक्यते इति एकः अर्थः। वर्षाकाले मार्गे अपतितया स्खलनं विना अवस्थातुं न शक्यते यतः तदा मार्गः अत्यन्तं पिच्छिलः भवति इति अपरः अर्थः। विरहिण्याः एतद्वचनं श्रुत्वा सखी पृच्छति, तरले चञ्चले उत्कण्ठितासि किम् इति। तदा विरहिणी अन्यथयति, नहि कामुकविषये नैव उत्कण्ठितास्मि किन्तु गमनमार्गः पिच्छिलः इति कारणात् उत्कण्ठितास्मि इति। अत्र गोपनीयः अर्थः कामाधिक्यात् वर्षाकाले पतिं विना स्थातुं न शक्यते इति एनम् अर्थम् अपतितया इति श्लेषेण विरहिणी प्रकाशयति। सख्याः प्रश्नानन्तरं पुनः नहि सखी पिच्छिलः पन्थाः इति कथनेन प्रकाशितमपि अभिप्रेतमर्थं विरहिणी अन्यथयति। अतः श्लेषेण अपघ्नुत्यलङ्कारः। इदानीम् अश्लेषेण अपघ्नुतिः एवम् उदाह्रियते। इह पुरो अनिल कंपित विग्रह मिलति का न वनस्पतिना लता। स्मरसि किं सखी कान्तरतोत्सवं नहि घनागम रीतिरुदाहृता। वर्षाकाले सखी विरहिणी नायिका च एवं परस्परं सम्भाषणं कुरुतः। इह अस्मिन् वर्षाकाले अनिलकम्पित विग्रह वायुना कंपितशरीरा का लता वनस्पतिना वृक्षेण सह पुरतः न मिलति न संयुक्ता भवति। सर्वा अपि संयुक्ता भवति इत्यर्थः। अनेन कामपीडिता कंपमाना का नाम वनिता प्रियेण सह संयुक्ता भवति अपि तु सर्वापि प्रियेण संयुक्ता भवति इति अर्थः व्यज्यते। एवं वदन्तीं नायिकां सखी पृच्छति, हे सखी, लता वृक्षयोः संयोगं विलोक्य कान्तस्य नायकस्य रथोत्सवं सुरतजन्यम् आनन्दं स्मरसि किम् इति। आत्मनः इंगितं सख्या ज्ञातम् इति मत्वा तद् गोपयितुं नायिका वदति।
न हि कान्तरतोत्सवं स्मरामि घनागमरीतिः वर्षाकालस्य अवस्था मया उदाहृता इति। अत्र इह पुरः अनिलकम्पितविग्रह इत्यादिना सुरतोत्सवस्मरणं व्यङ्ग्यं ज्ञायते। सः व्यङ्ग्यार्थः घनागमरीतिः इत्यादिना अश्लेषेण अन्यथा विधीयते। अतः अत्र अश्लेषेण अपह्नुत्यलङ्कारः भवति। अत्र विचारः एवमस्ति। काले वारिधराणाम् इत्यादिपद्ये एकः अर्थः श्लेषेण अन्यथा क्रियते। अतः वक्रोक्त्यलङ्कारात् अस्य को भेदः इति प्रश्नः। इदानीं केयूयं स्थल एव सम्प्रति वयं प्रश्नो विशेषाश्रयः इत्यादि यत् शब्दालङ्कारे वक्रोक्त्यलङ्कारस्य उदाहरणं दृष्टं, तत्र अर्थस्य अन्यथा विधानस्य सत्त्वेपि तत् परकर्तृकं वर्तते। अन्ये अर्थम् अन्यथा गृह्णन्ति, किन्तु काले वारिधराणाम् इत्यादि अपह्नुतिस्थले विरहिण्याः स्ववचनस्यैव अन्यथाकरणम् इति वक्रोक्ति अपह्नुत्योः भेदः ज्ञेयः। काले वारिधराणाम् इह पुरोनिल इत्यत्र अपह्नुतिस्थले व्याजोक्त्यलङ्कारलक्षणम् अन्वितं भवति इति आक्षेपः। व्याजोक्तिलक्षणं भवति व्याजोक्तिर्गोपनं व्याजादुद्भिन्नस्य वस्तुनः इति। प्रकटितस्य विषयस्य व्याजात् गोपनम् इति तदर्थः भवति। अपह्नुत्यलङ्कारे वक्त्रा गोपनीयः अर्थः पूर्वं प्रकाश्यते, व्याजोक्तौ पूर्वं सः न प्रकाश्यते इति तयोः भेदं ज्ञातव्यम् अस्माभिः। अपह्नुतिभेदः अपह्नुतिः अपह्नवपूर्वकारोपे आरूपपूर्वक अपह्नवे श्लेषेण अश्लेषेण अर्थतः प्रतिषेधे एवं रीत्या सम्भवति। अग्रे निश्चयालङ्कारं पश्यामः। अस्य लक्षणं भवति अन्यन्निषिध्य प्रकृतस्थापनं निश्चयः पुनः इति। अन्यत् नाम उपमानं, निषिध्य प्रतिषिध्य प्रकृतस्थापनं वर्णनीयस्य उपमेयस्य स्थापनं निश्चयालङ्कारः भवति। उपमेयस्य निश्चयः अस्ति इति अस्य अलङ्कारस्य निश्चयः इति नाम। अपह्नुत्यलङ्कारे उपमेयं निषिध्य उपमानं स्थाप्यते। अत्र उपमानं निषिध्य उपमेयं स्थाप्यते इति तयोः भेदः। निश्चयेपि प्रकृतस्थापनपूर्वकः अन्यनिषेधपूर्वकं प्रकृतस्थापनं चेति द्वैविध्यम्। तत्र प्रकृतस्थापनपूर्वकः अन्यनिषेधः। तस्य उदाहरणमेवमस्ति। वदनमिदं न सरोजं नयने नेन्दीवरे एते इह सविधे मुग्धदृशो भ्रमर मुदा किं परिभ्रमसि। सुन्दर्याः मुखसमीपे भ्रमन्तं मधुकरं दृष्ट्वा कश्चित् एवं वदति, हे भ्रमर, इदम् अवलोक्यमानं वस्तु वदनं मुखम् अस्ति, किन्तु सरोजं तव पानयोग्यं मधुविशिष्टं कमलं न। पुरतः विद्यमाने एते नयने नेत्रद्वन्द्वम् इन्दीवरे नीलकमले न। अतः सुन्दर्याः समीपे कथं हर्षेण परिभ्रमसि सञ्चरसि इति। अत्र सुन्दर्याः वदनं नयनद्वन्द्वं च उपमेयं, सरोजम् इन्दीवरद्वन्द्वं च उपमानम्। उपमेयभूतं वदननयनद्वन्द्वस्थापनं कृत्वा उपमानभूतसरोज इन्दीवरद्वन्द्वनिषेधः कृतः। अतः निश्चयस्य अयं प्रथमप्रकारः। हृदि बिसलताहारः नायं भुजङ्गमनायकः कुवलयदलश्रेणी कण्ठे नसागरलद्युतिः मलयजरजो नेदं भस्म प्रियारहिते मयि प्रहर न हरभ्रान्त्यानङ्ग क्रुधा किमु धावसि। अत्र बिसलताहारादिना निश्चयः वर्तते। निश्चयसन्देहयोः भेदः कः इति अत्र कश्चन प्रश्नः भवति। उपमेये उपमानस्य संशये सति सन्देहालङ्कारः। सः शुद्धः निश्चयगर्भः निश्चयान्तश्चेति त्रिविधः भवति। यत्र आदौ संशयः अन्ते निश्चयः स निश्चयान्तसन्देहः। इदानीं निश्चयस्य निश्चयान्तसन्देहस्य च भेदं ज्ञातम् इदानीम् अस्माभिः। निश्चयान्तसन्देहे संशयः निश्चयश्च एकस्मिन्नेव आश्रये भवति। एकस्यैव जनस्य आदौ संशयः अन्ते निश्चयः भवति इति उभयोः समानाधिकरण्यम्। अत्र निश्चयालङ्कारे तु एकस्य संशयः अपरस्य निश्चयः इति संशयनिश्चययोः वैयधिकरण्यमस्ति। यथा अत्र वदनमिदं न इति पद्ये मुखे भ्रमरस्य
कमलसंशयः वक्तुः मुखनिश्चयश्च वर्तते। तर्हि सामानाधिकरण्यनियमे प्रमाणाभावात् निश्चयालङ्कारः पृथक् न अङ्गीकर्तव्यः। वदनमिदं न सरोजम् इत्यत्र निश्चयान्तसन्देहालङ्कार एव भवतु इति चेत् न, अत्र भ्रमरस्यापि संशयः नास्ति। तर्हि भ्रमरस्य मुखे कमलभ्रान्तिरस्ति इति भ्रान्तिमानलङ्कारः भवतु इति चेत् तादृशभ्रमस्य चमत्कारत्वं नास्ति इत्यतः भ्रान्तिमान् इति शङ्का अपि न करणीया। अभेदः प्राधान्येन व्यज्यते चेत् रूपकध्वनिर्भवति। अत्र मुखकमलयोः अभेदः व्यज्यते इत्यतः रूपकध्वनिः भवतु इति शङ्का। न सरोजम् इति कमलनिषेधः शब्दतः व्यापारितः। तत्र न सरोजम् इति कमलनिषेधः शब्दतः प्रतिपादितः। अतः मुखं कमलम् इति अभेदः न व्यज्यते इत्यतः रूपकध्वनिर्नास्ति। तर्हि शुक्तौ रजतभ्रान्तं पुरुषम् उद्दिश्य नेयं शुक्तिः किन्तु रजतम् इति केनचिदुच्यते। अस्मिन् वाक्येऽपि निश्चयालङ्कारः भवतु इति न शङ्कनीयम्। चमत्काराभावात् अत्र सः अलङ्कारः नास्ति। एवं भ्रान्तिमदलङ्कारस्य लक्षणं दलप्रयोजनेन भवद्भिः ज्ञातम्। उदाहरणे लक्षणस्य समन्वयः अपि दर्शितः। उल्लेखालङ्कारस्य भेदः उदाहरणपुरस्सरं विवेचितः। उल्लेखालङ्कारः अलङ्कारान्तरैः कथं भिन्नः इति निरूपितम्। अपहृत्यलङ्कारः भेदैः सह प्रतिपादितः। निश्चयालङ्कारः अन्यैः अलङ्कारैः विलक्षणः इति प्रतिपादितमस्ति। एतत् सर्वमपि श्रुत्वा एवमेव लिखन्तु। लेखनेन तस्य स्पष्टता जायते। शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनोज्ञ भाषा